हरे कृष्णा। आज हम आदि शंकराचार्य कृत श्री श्री जगन्नाथ अष्टकम का पूर्ण रिकॉर्डिंग शुरू कर रहे हैं। आप सभी को हरे कृष्णा, सदर प्रणाम, हरि बोल। कदाचित् कालिंदी तट विपिन संगीत करावो, मुदा भीरी नारी वदन कमला स्वद मधुपः, रमा शंभु ब्रह्मामर पति गणेशार्चित पदो, जगन्नाथ स्वामी नयन पथगामी भवतु मे। भुजे सव्य वेणुं शिरा शिशिखि पिच्छं कटितटे, दुकूलं नेत्रान्ते सह चरिकटाक्षं विदधते, सदा श्री मधुवृंदावन वसति लीला परिचायो, जगन्नाथ स्वामी नयन पथगामी भवतु मे। महाम्भोधिस्थिरे कना करुचिरे नीलशिखरे, वसन् प्रसादान्त सहज बलभद्रेण बलिना, सुभद्रा मध्यस्था सका लसुर सेवा मसरदो, जगन्नाथ स्वामी नयन पथगामी भवतु मे। कृपा पारावार सजा लजलद श्रेणी रुचिरो, रमावाणी रामा स्वरद अमाला पंखेरु मुखा, सुरेंद्रेराराध्या श्रुति गणशिखागी चरितो, जगन्नाथ स्वामी नयन पथगामी भवतु मे। रथारूढो गच्छन् पथि मिलित बुदेव पटलैः, स्तुतिर्प्रादुर्भावं प्रति पदम् उपाकर्ण्यं सदयः, दया सिन्धुर्बन्धु सका लजगतां सिन्धुसुताया, जगन्नाथ स्वामी नयन पथगामी भवतु मे। परब्रह्म पीडा कुवा लय दलोत्फुल्ल नयनो, निवासी नीलांद्रौ निहित चरणोऽनन्त शिरसि, रसानंदी राधा सरा सवपुरालिंग न सुखो, जगन्नाथ स्वामी नयन पथगामी भवतु मे। न वै याचि राज्यं न च कनकमणि क्य विभवं, न याचेऽहं रम्यां सकल जनकाम्यं वरवधुं, सदा काले काले प्रमाथपति गीतचरितो, जगन्नाथ स्वामी नयन पथगामी भवतु मे। हरत्वं संसारं धृता तरम् असारं सुरपते, हरत्वं पापानां विता। भक्तिमापारं यादवपते अहो दीननाथे निहितचरणो निश्चितमिदं जगन्नाथ स्वामी नयन पथगामी भवतु मे। जगन्नाथाष्टकं पुण्यं यः पठेत् प्रयतः शुचिः सर्वपाप विशुद्धात्मा विष्णुलोकं स गच्छति। इति श्रीमद् आदि शंकराचार्यं प्रणीतं जगन्नाथाष्टकं संपूर्णम्। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा।